दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरम् वन्दे स्मर्तृगामी सनोऽवतु दीनबन्धुम् कृपासिन्धुम् सर्वकारणकारणम् सर्वरक्षाकरम् वन्दे स्मर्तृगामी सनोऽवतु शरणागतदीनार्तपरित्राणपरायणम् नारायणम् विभुम् वन्दे स्मर्तृगामी सनोऽवतु सर्वानर्थहरम् देवम् सर्वमङ्गलमङ्गलम् सर्वक्लेशहरम् वन्दे स्मर्तृगामी सनोऽवतु ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी सनोऽवतु शोषणम् पापपङ्कस्य दीपनम् ज्ञानतेजसः तापप्रशमनम् वन्दे स्मर्तृगामी सनोऽवतु सर्वरोगप्रशमनम् सर्वपीडानिवारणम् विपदुद्धरणम् वन्दे स्मर्तृगामी सनोऽवतु जन्म संसारबन्धघ्नम् स्वरूपानन्ददायकम् निःश्रेयसपदम् वन्दे स्मर्तृगामी सनोऽवतु जयलाभयशः कामदातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमम् प्रपठेत् सुकृती भवेत् दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरम् वन्दे स्मर्तृगामी सनोऽवतु दीनबन्धुम् कृपासिन्धुम् सर्वकारणकारणम् सर्वरक्षाकरम् वन्दे स्मर्तृगामी सनोऽवतु शरणागतदीनार्तपरित्राणपरायणम् नारायणम् विभुम् वन्दे स्मर्तृगामी सनोऽवतु सर्वानर्थहरम् देवम् सर्वमङ्गलमङ्गलम् सर्वक्लेशहरम् वन्दे स्मर्तृगामी सनोऽवतु ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी सनोऽवतु शोषणम् पापपङ्कस्य दीपनम् ज्ञानतेजसः तापप्रशमनम् वन्दे स्मर्तृगामी सनोऽवतु सर्वरोगप्रशमनम् सर्वपीडानिवारणम् विपदुद्धरणम् वन्दे स्मर्तृगामी सनोऽवतु जन्म संसारबन्धघ्नम् स्वरूपानन्ददायकम् निःश्रेयसपदम् वन्दे स्मर्तृगामी सनोऽवतु जयलाभयशः कामदातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमम् प्रपठेत् सुकृती भवेत् दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरम् वन्दे स्मर्तृगामी सनोऽवतु दीनबन्धुम् कृपासिन्धुम् सर्वकारणकारणम् सर्वरक्षाकरम् वन्दे स्मर्तृगामी सनोऽवतु शरणागतदीनार्तपरित्राणपरायणम् नारायणम् विभुम् वन्दे स्मर्तृगामी सनोऽवतु सर्वानर्थहरम् देवम् सर्वमङ्गलमङ्गलम् सर्वक्लेशहरम् वन्दे स्मर्तृगामी सनोऽवतु ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी सनोऽवतु शोषणम् पापपङ्कस्य दीपनम् ज्ञानतेजसः तापप्रशमनम् वन्दे स्मर्तृगामी सनोऽवतु सर्वरोगप्रशमनम् सर्वपीडानिवारणम् विपदुद्धरणम् वन्दे स्मर्तृगामी सनोऽवतु जन्म संसारबन्धघ्नम् स्वरूपानन्ददायकम् निःश्रेयसपदम् वन्दे स्मर्तृगामी सनोऽवतु जयलाभयशः कामदातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमम् प्रपठेत् सुकृती भवेत् दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरम् वन्दे स्मर्तृगामी सनोऽवतु दीनबन्धुम् कृपासिन्धुम् सर्वकारणकारणम् सर्वरक्षाकरम् वन्दे स्मर्तृगामी सनोऽवतु शरणागतदीनार्तपरित्राणपरायणम्
नारायणम् विभुम् वन्दे स्मर्तृगामी सनोऽवतु सर्वानर्थहरम् देवम् सर्वमङ्गलमङ्गलम् सर्वक्लेशहरम् वन्दे स्मर्तृगामी सनोऽवतु ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी सनोऽवतु शोषणम् पापपङ्कस्य दीपनम् ज्ञानतेजसः तापप्रशमनम् वन्दे स्मर्तृगामी सनोऽवतु सर्वरोगप्रशमनम् सर्वपीडानिवारणम् विपदुद्धरणम् वन्दे स्मर्तृगामी सनोऽवतु जन्म संसारबन्धज्ञम् स्वरूपानन्ददायकम् निःश्रेयसपदम् वन्दे स्मर्तृगामी सनोऽवतु जयलाभयशः कामदातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमम् प्रपठेत् सुकृती भवेत् दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरम् वन्दे स्मर्तृगामी सनोऽवतु दीनबन्धुम् कृपासिन्धुम् सर्वकारणकारणम् सर्वरक्षाकरम् वन्दे स्मर्तृगामी सनोऽवतु शरणागतदीनार्तपरित्राणपरायणम् नारायणम् विभुम् वन्दे स्मर्तृगामी सनोऽवतु सर्वानर्थहरम् देवम् सर्वमङ्गलमङ्गलम् सर्वक्लेशहरम् वन्दे स्मर्तृगामी सनोऽवतु ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी सनोऽवतु शोषणम् पापपङ्कस्य दीपनम् ज्ञानतेजसः तापप्रशमनम् वन्दे स्मर्तृगामी सनोऽवतु सर्वरोगप्रशमनम् सर्वपीडानिवारणम् विपदुद्धरणम् वन्दे स्मर्तृगामी सनोऽवतु जन्म संसारबन्धज्ञम् स्वरूपानन्ददायकम् निःश्रेयसपदम् वन्दे स्मर्तृगामी सनोऽवतु जयलाभयशः कामदातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमम् प्रपठेत् सुकृती भवेत् दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरम् वन्दे स्मर्तृगामी सनोऽवतु दीनबन्धुम् कृपासिन्धुम् सर्वकारणकारणम् सर्वरक्षाकरम् वन्दे स्मर्तृगामी सनोऽवतु शरणागतदीनार्तपरित्राणपरायणम् नारायणम् विभुम् वन्दे स्मर्तृगामी सनोऽवतु सर्वानर्थहरम् देवम् सर्वमङ्गलमङ्गलम् सर्वक्लेशहरम् वन्दे स्मर्तृगामी सनोऽवतु ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी सनोऽवतु शोषणम् पापपङ्कस्य दीपनम् ज्ञानतेजसः तापप्रशमनम् वन्दे स्मर्तृगामी सनोऽवतु सर्वरोगप्रशमनम् सर्वपीडानिवारणम् विपदुद्धरणम् वन्दे स्मर्तृगामी सनोऽवतु जन्म संसारबन्धज्ञम् स्वरूपानन्ददायकम् निःश्रेयसपदम् वन्दे स्मर्तृगामी सनोऽवतु जयलाभयशः कामदातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमम् प्रपठेत् सुकृती भवेत् दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरम् वन्दे स्मर्तृगामी सनोऽवतु दीनबन्धुम् कृपासिन्धुम् सर्वकारणकारणम् सर्वरक्षाकरम् वन्दे स्मर्तृगामी सनोऽवतु शरणागतदीनार्तपरित्राणपरायणम् नारायणम् विभुम् वन्दे स्मर्तृगामी सनोऽवतु सर्वानर्थहरम् देवम् सर्वमङ्गलमङ्गलम् सर्वक्लेशहरम् वन्दे स्मर्तृगामी सनोऽवतु ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी सनोऽवतु
शोषणम् पापपङ्कस्य दीपनम् ज्ञानतेजसः तापप्रशमनम् वन्दे स्मर्तृगामी सनोऽवतु सर्वरोगप्रशमनम् सर्वपीडानिवारणम् विपदुद्धरणम् वन्दे स्मर्तृगामी सनोऽवतु जन्म संसारबन्धघ्नम् स्वरूपानन्ददायकम् निःश्रेयसपदम् वन्दे स्मर्तृगामी सनोऽवतु जयलाभयशः कामदातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमम् प्रपठेत् सुकृती भवेत् दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरम् वन्दे स्मर्तृगामी सनोऽवतु दीनबन्धुम् कृपासिन्धुम् सर्वकारणकारणम् सर्वरक्षाकरम् वन्दे स्मर्तृगामी सनोऽवतु शरणागतदीनार्तपरित्राणपरायणम् नारायणम् विभुम् वन्दे स्मर्तृगामी सनोऽवतु सर्वानर्थहरम् देवम् सर्वमङ्गलमङ्गलम् सर्वक्लेशहरम् वन्दे स्मर्तृगामी सनोऽवतु ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी सनोऽवतु शोषणम् पापपङ्कस्य दीपनम् ज्ञानतेजसः तापप्रशमनम् वन्दे स्मर्तृगामी सनोऽवतु सर्वरोगप्रशमनम् सर्वपीडानिवारणम् विपदुद्धरणम् वन्दे स्मर्तृगामी सनोऽवतु जन्म संसारबन्धघ्नम् स्वरूपानन्ददायकम् निःश्रेयसपदम् वन्दे स्मर्तृगामी सनोऽवतु जयलाभयशः कामदातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमम् प्रपठेत् सुकृती भवेत् दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरम् वन्दे स्मर्तृगामी सनोऽवतु दीनबन्धुम् कृपासिन्धुम् सर्वकारणकारणम् सर्वरक्षाकरम् वन्दे स्मर्तृगामी सनोऽवतु शरणागतदीनार्तपरित्राणपरायणम् नारायणम् विभुम् वन्दे स्मर्तृगामी सनोऽवतु सर्वानर्थहरम् देवम् सर्वमङ्गलमङ्गलम् सर्वक्लेशहरम् वन्दे स्मर्तृगामी सनोऽवतु ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी सनोऽवतु शोषणम् पापपङ्कस्य दीपनम् ज्ञानतेजसः तापप्रशमनम् वन्दे स्मर्तृगामी सनोऽवतु सर्वरोगप्रशमनम् सर्वपीडानिवारणम् विपदुद्धरणम् वन्दे स्मर्तृगामी सनोऽवतु जन्म संसारबन्धघ्नम् स्वरूपानन्ददायकम् निःश्रेयसपदम् वन्दे स्मर्तृगामी सनोऽवतु जयलाभयशः कामदातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमम् प्रपठेत् सुकृती भवेत् दत्तात्रेयम् महात्मानम् वरदम् भक्तवत्सलम् प्रपन्नार्तिहरम् वन्दे स्मर्तृगामी सनोऽवतु दीनबन्धुम् कृपासिन्धुम् सर्वकारणकारणम् सर्वरक्षाकरम् वन्दे स्मर्तृगामी सनोऽवतु शरणागतदीनार्तपरित्राणपरायणम् नारायणम् विभुम् वन्दे स्मर्तृगामी सनोऽवतु सर्वानर्थहरम् देवम् सर्वमङ्गलमङ्गलम् सर्वक्लेशहरम् वन्दे स्मर्तृगामी सनोऽवतु ब्रह्मण्यम् धर्मतत्त्वज्ञम् भक्तकीर्तिविवर्धनम् भक्ताभीष्टप्रदम् वन्दे स्मर्तृगामी सनोऽवतु शोषणम् पापपङ्कस्य दीपनम् ज्ञानतेजसः तापप्रशमनम् वन्दे स्मर्तृगामी सनोऽवतु सर्वरोगप्रशमनम् सर्वपीडानिवारणम् विपदुद्धरणम् वन्दे स्मर्तृगामी सनोऽवतु जन्म संसारबन्धघ्नम् स्वरूपानन्ददायकम्
निःश्रेयसपदम् वन्दे स्मर्तृगामी सनोऽवतु जयलाभयशः कामदातुर्दत्तस्य यस्तवम् भोगमोक्षप्रदस्येमम् प्रपठेत् सुकृती भवेत्।